विभिन्नानां विचारधाराणां मध्ये समन्वयं पश्यन्तः जनास्तु विरलाः एव. तादृशः कश्चित् भारतीयत्वस्य आत्मसात्कर्ता, राष्ट्रीयतायाः साक्षात्कर्ता, भावैक्यदर्शी, मतीयसामरस्यदर्शी कश्चित् विद्वान् शिक्षकः अस्माकं पुरतः विद्यते. पण्डितः गुलाम दस्तगीर महोदयः तत्र भवान्. नमस्कारः महोदय. वयं ज्ञातुम् इच्छामः यत् भवतः अभिरुचिः संस्कृतक्षेत्रे कथम् उत्पन्ना इति. उत्तरार्थं मया एवमेव कथ्यते, ईश्वरेच्छा इत्येव. अन्यत् किमपि न हि कर्तुं शक्नोमि. संस्कृते किं किम् अध्ययनं प्रवृत्तं, केषां शास्त्राणाम् अध्ययनं? सर्वे नाटकानि, वेदाः, अधुनापि वेदाः तु मम सङ्ग्रहे सन्ति एव. सर्वे सन्ति, नाम सप्तसरोवरतः अपि, पुनश्च सार्वदेशिक आर्यप्रतिनिधिसभाद्वारा प्रकाशिता अपि, एते सर्वे ऋग्वेदादि सर्वे वेदग्रन्थाः मम समीपे सन्ति. श्रीमन्, संस्कृतप्रचारकत्वगुणः भवती कथम् आगतः? संस्कृतभाषा विशिष्टजातीयानां, विशेषतः ब्राह्मणानां भाषा अस्ति. किमर्थम् एषा भाषा शिक्षणक्रमे मा भवतु इति विरोधापि समारब्धा. तस्मिन् समये ब्राह्मणेतरजनाः अग्रे भवन्तु इति प्रचारः प्राचलत्, तद्विषयं निवेदनम् इत्यादिकं प्राचलत्. तस्मिन् समये मम उदयः जातः, गुलाम दस्तगीर् इति नाम्ना. अत्र जङ्गलीपि दर्गा इति समाधिस्थलमस्ति, अहं भक्तः अपि. तत्र मया ध्यानमग्नः एकदा जातः. तस्मिन् ध्यानमग्नसमये अवस्थायां समाधिस्थलतः जङ्गलीपि अयं मुस्लिमः, सैयदवंशीयः, औलिया इत्यादि अयं समाधिस्थलतः संस्कृतभाषायाः एकः श्लोकः श्रावितः जातः. विपदो नैव विपदः, सम्पदो नैव सम्पदः, विपदविस्मरणं विष्णोः, सम्पन्नारायणस्मृतिः वारं वारम्. अनेन मार्गेण सः श्लोकः मम कण्ठस्थी जातः. मौलानामहोदयेन कथितम्, अधुना अनुमतिः प्राप्ता. कथं, तत्र अल्लाहस्य उच्चारणमपि नास्ति, नामधेयमपि नास्ति, न अल्लाह इति अस्ति शब्दः. प्रतीकरूपेण तत् विपद्विस्मरणं विष्णोः, विष्णोः विस्मरणं नाम विपत्तिः, नाम अल्लाहस्य विस्मरणं नाम विपत्तिः. सम्पन्नारायणस्मृतिः, तदा प्रवृत्ति अहं प्रकटरूपेण प्रचारकत्वेन गुलाम दस्तगीर् इति नाम्ना प्रकटरूपेण प्रचारकः जातः इति मूलं. तत्र मुस्लिमेषु केचन संस्कृतज्ञाः आसन् इति? बहवः सन्ति इति. मम मुस्लिम संस्कृतसेवकः इति पुस्तकं मया सङ्कलनं कृतवती आसीत्. अत्र इतिहासकालतः अत्र सर्वे मया सङ्कलिताः, विचाराः सङ्कलिताः सन्ति. तत्र सर्वं ज्ञानं भवति, एतद्विषये भवद्भिः अवश्यम् अवलोकनीयः, अवलोकनीयं, पठनीयं, तथा अन्यत्र प्रचारणीयमपि. मुस्लिमः अयम् एकः, गुलामः एव नास्ति. अनेके इतिहासकालतः सन्ति. शिक्षकत्वेन भवतः दीर्घकालीनः अनुभवः दृश्यते, अध्यापनरीतिः कथं भवेत् इति भवतः अभिमतम्? अध्यापनरीतिः तु संस्कृतभाषाम् अनुसृत्य यदि कथनीयं स्यात्, प्राचीनप्रणालीम् अनुसृत्य संस्कृतभाषाः अध्ययनं भवतु. परन्तु तद्विषये अधुना मान्यता न चलति इति कृत्वा अस्माभिः अधुना अष्टमवर्गता, महाराष्ट्रे अष्टमवर्गता अस्माभिः संस्कृतमाध्यमेन, केवलं संस्कृतमाध्यमेनैव, केवलं कृतिद्वारा, आचरणद्वारा एव प्रात्यक्षिकपाठम् अस्माभिः लिखितः अस्ति. सन्त आधुनिकं संस्कृतं यथा, तद्विषये प्रश्नः कृतः. तदर्थं मया एका सुदीर्घा शोधलेखा लिखिता, पठिता अपि.
शिष्यंतराणि संस्कृतभाषा स्थित्यन्तराणि एवं वेदपूर्वकाले संस्कृतम् आसीत् भाषायाः विकासः कथं वेदपूर्वकाले संस्कृतम् आसीत् अतः यदा तत्र संस्कृतभाषाम् अवतीर्णा जाता नाम वेदः इति प्रथमं स्थित्यन्तरं तदनन्तरं ब्राह्मण आरण्यकं द्वितीयं स्थित्यन्तरं तृतीयं स्थितम् उपनिषदां स्थित्यन्तरं भाषा भिन्ना एव अस्ति स्थितिः तथा गतिः अपि भिन्ना एव अस्ति पुनश्च तत्र विशेषता सूत्रवाङ्मयम् आगतं सूत्रवाङ्मयं संस्कृतेन विना अन्यत्र कस्मिन्नपि वाङ्मये न सति सूत्रवाङ्मयं कस्मिन्नपि वाङ्मये नास्ति सूत्रं स्वतन्त्रं बृहत् वाङ्मये अस्ति न किञ्चित् यथा बहूनि सूत्राणि सूत्रवाङ्मयम् अस्ति एतत् चतुर्थं पञ्चमं पुराणादिमहाकाव्यानि तदनन्तरं पुनश्च विदग्धसंस्कृतम् इति एतादृशं दशमं संस्कृतम् इति नाम अधुनातनीयं संस्कृतं नाम अस्माकं संस्कृतपाठकानां लेखकानां संस्कृतं यथा तत्र आङ्ग्लशब्दानां परकीयशब्दानां प्रयोगः तत्र संस्कृतेन संस्कृतीकरणं जातमस्ति इति एतत् दशमं स्थित्यन्तरम् इति मया प्रदर्शितं श्लोकः भवतः शिक्षणपद्धतौ तत्र चतुर्भाषासूत्रस्य अनुष्ठानार्थम् आग्रहः मया कथ्यते अत्र त्रिभाषासूत्रं मान्यतां गतं यथा मुख्य उद्देशः त्रिभाषासूत्रस्य अयम् अस्माकं शैक्षणिकं बहुभाषिकं भवतु यथा अस्माकं भारतदेशः बहुभाषिकः अस्ति बहुभाषाशिक्षणम् अत्यावश्यकम् इति कृत्वा बहुभाषा भवति यथा प्रथमतः त्रिभाषासूत्रम् आगतं प्रथममातृभाषा अथवा माध्यमभाषा अथवा प्रदेशभाषा द्वितीयभाषा हिन्दीभाषा तृतीयभाषा आङ्ग्लभाषा जगतः जगतः व्यवहारभाषा इति कृत्वा एतदर्थं त्रिभाषासूत्रम् आगतं परन्तु अत्र संस्कृतस्य स्थानमेव नास्ति अतः चतुर्थं चतुर्थं चतुर्भाषासूत्रं भवतु संस्कृतेन सह इति आग्रहः चलति पुनश्च अत्र एवं विचारते यथा उदाहरणार्थं संस्कृते कुराणग्रन्थस्य अनुवादः जातः अस्ति सत्यदेववर्मणा अयम् अनुवादः कृतः परन्तु तत्र तेन मक्का इत्यस्य कृते महाकालः भाषान्तरदृष्ट्या योग्यः शब्दः अस्ति मदीना इत्यस्य कृते मदहीना भाषान्तरस्य योग्यः शब्दः अस्ति परन्तु पुनः च तथा मुस्लिमैः प्रश्नः कृतः अस्माकं मक्का कुत्र गता अस्माकं मदीना कुत्र गता इति प्रश्नः कृतः इति कृत्वा मया मक्का इति महाकालः मदीना इति मदहीनः इति शब्दप्रयोगेण मया अनुवादः कृतः अस्ति सिद्धः अस्ति हस्तलिखितः सिद्धः अस्ति तद्विषये अयमेव आशयः तत्र अन्यत् किमपि न प्रकाशितः अस्ति अथवा न हस्तलिखितरूपेण अद्यापि अस्ति प्रकाशः अस्ति व्ययरूपेण तत्र प्रथमतः सिद्धीकरणम् आवश्यकमस्ति तदर्थं प्रयत्नः चलन्ति महोदय अद्यतनयुवाजनेभ्यः भवतः सन्देशः कः मम सन्देशः तु विशेषतया एवमेव अस्ति अनेन श्लोकमाध्यमेन मया सूच्यते न सन्ध्यां सन्धत्ते नियमित नमाजं न कुरुते न मौञ्जीबन्धं कलयति वा सुन्नतविधिं न रोजां जानीते व्रतव्यवहरे नैव कुरुते न काशी मक्का वा शिव शिव न हिन्दुर्न यवनः इति सन्देशः नाम मम संस्कृते एतादृशः पाठः अपि सन्ति इति कृत्वा संस्कृतस्य अभ्यासः कर्तव्यः प्रयत्नेन अपि कर्तव्यः इति मम सन्देशः नमो नमः मनसा च भावैक्यदर्शिनः भवतः सन्दर्शनेन आचरणेन अपि वयं बहु उपकृताः स्मः वयं धन्यवादान् वितरामः धन्यवादः भवतां सर्वेषां कृते यथा विशेषतः
ಧನ್ಯವಾದಗಳು.